मान्यः सर्वेभ्यः नमस्कारः। अमरकोशः इत्याख्यायाः कक्षायाः द्वितीये अस्मिन् सत्रे आहत्य तृतीयं, परन्तु उपोद्घातात् अतिरिच्य तृतीये अस्मिन् सत्रे तत्र भवतां समेषां स्वागतमस्ति। सूचयामि, प्रार्थये च भवन्तः आत्मानं सर्वेपि म्यूट् एव स्थापयन्तु। यदि किमपि वक्तव्यं भवति तर्हि वदन्तु। प्रश्नोत्तरं तु पाठान्ते भविष्यति। अस्तु मान्यः, तत्र वयम् अस्याः द्वितीयायाः कक्षायाः आरम्भं मङ्गलमुखेन कुर्मः। एकक्षणम् अहं स्क्रीन् शेर् करिष्यामि। मान्यः, किं भवन्तः एतद् वर्ड् फैल् द्रष्टुं शक्नुवन्ति? समीचीनम्। अस्तु, तर्हि आयन्तु मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः। अधुना वयं गतसत्रे यद्यत् पठितवन्तः तत् एकवारं स्मरामः। गते सत्रे नाम प्रथमायां कक्षायाम् अस्माभिः मङ्गलाचरणं पठितं। मङ्गलाचरणस्य अन्वयः, अस्य द्विधा अन्वयः, अस्य मङ्गलाचरणस्य च कः अर्थः भवति, कथम् अत्र अर्थवैविध्यं सम्भवति, मङ्गलाचरणे अत्र सः शब्देन कः ग्राह्यः, तत्र के मतभेदाः भवितुमर्हन्ति इति सर्वमपि आलोच्य अस्माभिः गते पाठे मङ्गले अत्र विचारः प्रतिपादितः, मङ्गलस्य अर्थः अवगतः। यद्यपि मङ्गलविषये इतोपि वदामि चेत् बहु किमपि अस्ति, परन्तु तावद् मया विस्तरेण अत्र नोक्तं। तत्र मङ्गलवैविध्यानि अपि भवन्ति, नमस्कारात्मकं, आशीर्वादात्मकं, वस्तुनिर्देशात्मकम्, एवं रीत्या तत्र मङ्गलाचरणानि भवन्ति। अत्र तु वस्तुतः स्तुतिपरकं मङ्गलम् इत्येव अवगन्तव्यं। नाम कस्यचन तस्य नाम सः ईश्वरः, आत्मा, परमात्मा वा, तस्य अत्र सेवनं करणीयम् इति तस्य सङ्कीर्तनम् अस्मिन् मङ्गले कृतमस्ति। तदनन्तरम् अस्माभिः अभिधेयविषयः पठितः। नाम किं ग्रन्थकारः आरभते, अस्य ग्रन्थस्य किं नाम अस्ति, किं सः अत्र वक्तुम् इच्छति ग्रन्थे इति अभिधेयस्य नाम प्रतिपाद्यस्य विषयस्य तत्र परिचयः अस्माभिः प्राप्तः। अन्यतन्त्राणि समाहृत्य संक्षिप्तैः प्रतिसंस्कृतैः वर्गैः सम्पूर्णं नामलिङ्गानुशासनम् उच्यते। नाम नामलिङ्गानुशासनम् इति मम अस्य ग्रन्थस्य नाम अस्ति। पश्यन्तु, अमरकोशः इति नामकरणं तु अस्माभिः पश्चात् प्रसिद्ध्या कृतं। वस्तुतः अस्य कोशस्य मुख्यं नाम नामलिङ्गानुशासनम् इति भवति। अस्माकं वस्तुतः पूर्वजाः तादृशाः भवन्ति स्म। यशः प्राप्तिः मया करणीया इति लेशमपि तेषु रागः न भवति स्म। मम नाम सङ्कीर्तितं भवतु। अतः एव भवन्तः अन्यान् अपि ऋषीन् पश्यन्ति चेत्, यथा उदाहरणाय महर्षिः पाणिनिः न कुत्रापि पाणिनीयपञ्चाङ्गे उक्तवान्
यत् मया पाणिनिना एषः ग्रन्थः रच्यते अथवा अहं रचयामि अथवा एतत् मया कृतं नैव। निस्वार्थभावेन लोकोपकाराय कार्यं कुर्वन्ति, अतएव ते शिष्टाः। अतएव अस्य ग्रन्थस्य नाम नामलिङ्गानुशासनम्। सम्पूर्णं वर्गैः उच्यते मया अमरकोशः इति न उक्तवान्, नामलिङ्गानुशासनम् इति उक्तवान्। अपि च गते पाठे अस्य मया विस्तृतरूपेण व्याख्या कृता, किञ्च प्रसिद्धा सुधा व्याख्या या अस्ति तां व्याख्यामादाय अस्य श्लोकस्य मया प्रतिपादनं कृतमासीत्। किञ्चित् अनवधानकारणात् गते पाठे व्याख्यायाः अंशः दर्शयितुं यः न मया शक्तः अत्र, सः पाठ्यांशः पश्चात् यूट्यूब् मध्ये योजितः आसीत्। भवद्भिः सः अंशः दृष्टः स्यात् अथवा पश्चात् वा भवन्तः पश्यन्तु इति अभिधेय प्रयोजनान्तः अभिधेय प्रतिपादनान्तः प्रथमः पाठः अस्माकं गतपाठः प्रवृत्तः। मान्यः, तत्र पर्वकालः अस्ति। भवत्सु बहवः अद्य पर्वणि अपि, नाम विजयदशमी पर्वणि अपि गतदिवसे यद्यपि प्रवृत्तं, परन्तु क्वचित् दिनद्वयस्यापि आचरणं भवति, यथा दक्षिणे उत्तरेपि क्वचित्। तथापि भवन्तः आगताः अद्य द्वितीयपाठं प्रति ये केऽपि आगताः भवन्तः सर्वेभ्यः धन्यवादः। पुनः पुनः च स्वागतम्। अहम् अवगच्छामि भवन्तः स्वस्वकार्येषु अतिव्यस्ताः सन्तः पिपठिषया विद्याव्यसनेन च आयान्ति एतादृशशास्त्रीयं विषयं श्रुत्वा। धन्योऽस्मि, भवद्भ्यश्च धन्यवादाः। अतः अद्यतनकक्षा मया बहु दीर्घा न करिष्यते, अर्धघण्टात्मिका तु करिष्यते। अर्धघण्टात्मिका अद्यतनकक्षा करिष्यते। ततः परं प्रश्नोत्तरं भविष्यति। अग्रिमसप्ताहादारभ्य तु यथा पूर्वमुक्तमेव अस्ति 45 मिनिट्स् कक्षा, ततः 15 निमेषाः शङ्कासमाधानार्थम् अथवा प्रश्नोत्तरार्थम्। अस्तु मन्ये। इदानीं ग्रन्थकारः अग्रे श्लोकत्रितयेन अथवा श्लोकत्रयेण मम अस्मिन् अमरकोशग्रन्थे अथवा नामलिङ्गानुशासनम् इत्याख्ये ग्रन्थे भवद्भिः कथं शब्दानां लिङ्गज्ञानं कर्तव्यम् इति प्रतिपादयिष्यति। तदिदं प्रतिपादनम् अस्माभिः अधुना द्रष्टव्यं वर्तते। यथा मया गतपाठेऽपि काचित् चर्चा कृता आसीत् खलु, यत् यथा व्याकरणशास्त्रम् अवगन्तव्यं चेत् तस्य व्याकरणशास्त्रस्य संज्ञाः परिभाषाः च सुष्ठु बुद्धौ उपस्थापनीयाः भवन्ति। एवमेव अमराकृतिः नाम अमरसिंहस्य अमरकृतिः, अमरसिंहस्य एषा कृतिः यदि अस्माभिः अवगन्तव्या, तर्हि अत्रापि केचन सिद्धान्ताः, शब्दानां ज्ञानस्य केचन उपायाः उक्ताः वर्तन्ते। ते उपायाः अत्र उच्यमानाः सन्ति। तेषु मुख्यं भवति लिङ्गज्ञानोपायः। यद्यपि अर्थं तु तत्र तत्र शब्दानां कथयिष्यति एव कः ग्रन्थकारः अग्रे, परन्तु संस्कृतवाङ्मये तावत् शब्दस्य लिङ्गं कथं ज्ञातव्यम् इति विशेषः अस्ति। यतः वाक्यसंरचनादृष्ट्या शब्दस्य लिङ्गज्ञानम् अपेक्षितं भवति। यथा लोके प्राधान्येन इति न, कार्त्स्न्येन एव लिङ्गत्रयं दृश्यते। पुल्लिङ्गं नपुंसक स्त्रीलिङ्गं नपुंसकलिङ्गं च। तद्वत् एतादृशः लिङ्गाख्यः कश्चन धर्मः शब्दानामपि भवति। शब्दाः स्त्रीलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति। केचन शब्दाः उभयलिङ्गिनः भवन्ति, केचन शब्दाः नित्यलिङ्गिनः भवन्ति, केचन शब्दाः त्रिषु अपि लिङ्गेषु भवन्ति। समीचीनम्। अतः मम अस्मिन् ग्रन्थे, मम नाम अमरसिंहस्य अस्मिन् ग्रन्थे, तत्र लिङ्गानां ज्ञानं
कथं भवतु इति एषः विषयः अधुना अग्रे श्लोकत्रयेण सम्यक् अवगन्तव्यः अस्ति। अतः अहम् आदौ तृतीयं श्लोकं वाचयामि, भवन्तः अनुवदन्तु। मया सह कश्चन काचिद् वा एकः एका अनुवक्तुं शक्नोति। ततः अहम् एकमेकं श्लोकम् आदाय तस्य सरलार्थं कथयिष्यामि। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंनपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् इति अस्ति। यद्यपि पारायणम् अधुना नाम अस्य श्लोकस्य उच्चारणम् अस्माभिः कृतं, भवद्भिः लक्षितं स्यात् तत्र टेलिग्राम् समूहे श्लोकपारायणमिति कृत्वापि मया अवान्तरसमूहः एकः कृतः अस्ति, टापिक्। तत्र अहं कालान्तरं पारायणमपि कृत्वा स्थापयिष्यामि। भवन्तः रिक्तकाले तत्र श्रोतुं शक्ष्यन्ति, पारायणाभ्यासमपि कर्तुं शक्नुवन्ति। अपि च एकं विशेषं किञ्चित् कथयामि। यदि भवताम् अवस्था लघ्वी अस्ति, नाम बाल्यावस्थापन्नाः केऽपि अत्र वर्तन्ते, अथवा बाल्यावस्थावन्ति अपत्यानि भवतां सन्ति, तर्हि तेषां तु कण्ठस्थीकरणं सुकरं। बाल्ये मतिः तीक्ष्णा भवति, यत् पठामः सकृत्पठनेनापि कदाचित् बुद्धौ तिष्ठति। परन्तु ज्येष्ठवयस्काः यदि भवन्तः सन्ति तर्हि चिन्ता मास्तु, पारायणं कुर्वन्तु। पारायणस्य लाभः भवति, कण्ठस्थीकरणे बलस्य प्रयोगः मास्तु, विषयस्य अवगमनं भवतु, पारायणं भवतु। आदौ वस्तुतः पारायणं भवतु, तदनन्तरं श्लोकस्य अर्थस्य अवगमनं भवतु। एतद्वयं पर्याप्तम् अस्ति शब्दज्ञानाय। अतः ज्येष्ठवयस्काः वा स्याम, कनिष्ठवयस्काः वा स्याम, विपठिषा अस्ति चेत् अलं, ज्ञानार्जनं तु निश्चयेन भवत्येव। अस्तु, प्रकृतमनुसरामः मान्यः। एतेषां श्लोकानां मया पृथक् अन्वयः न लिखितः। कुतः इति चेत् बहु क्लिष्टतया अत्र शब्दानां सम्बन्धः अवगन्तव्यः इति नास्ति एव। यतः अस्माकम् अमरसिंहमहोदयः सरलया भाषया लिखति, सरलेण क्रमेण शब्दार्थज्ञानं भवतु इत्येव तस्य उद्देश्यं भवति। क्लिष्टभाषां प्रयुज्य पाण्डित्यप्रदर्शनम् इति तस्य लक्ष्यं नास्ति। अतः अन्वयः सरलः एव अस्ति, भवन्तः स्वयमेव अवगमिष्यन्ति। पश्यन्तु, नाम प्रायशः रूपभेदेन साहचर्याच्च कुत्रचित्, अस्य पदच्छेदं कथयति। प्रायशः इति अव्ययपदं भवति। रूपभेदेन तृतीयाविभक्तेः एकवचनं भवति पुल्लिङ्गे। साहचर्यात्, साहचर्य इति शब्दस्य पञ्चमी विभक्तेः एकवचनं, च इति अव्ययं, कुत्रचित् इत्यपि अव्ययपदं भवति। स्त्रीपुंनपुंसकम् इति प्रथमविभक्तेः एकवचने भवति, नपुंसकलिङ्गे एव भवति इदं पदं, समाहारद्वन्द्वः अस्ति इति कारणात्। ज्ञेयम् इत्यपि तत्र नपुंसकलिङ्गे भवति, प्रथमविभक्तेः एकवचनं। तद्विशेषविधेः इति षष्ठीविभक्तेः एकवचनं भवति, समस्तपदं भवति। अस्य व्याख्यानमपि करिष्यते। क्वचित् इत्यपि अव्ययं भवति। क्वचित्, कुत्रचित् इत्यनयोः अर्थः समानः। अस्तु, श्लोकम् इतः गृह्णीयाम। स्त्रीपुंनपुंसकं ज्ञेयं, स्त्री च पुमाञ्च नपुंसकश्च, स्त्रीपुंनपुंसकं समाहारद्वन्द्वः अत्र वर्तते। समीचीनं। नाम स्त्री ज्ञातव्या चेत्, पुमान् ज्ञातव्यश्चेत्, नपुंसकं ज्ञातव्यं चेत् तर्हि अनेन प्रकारेण ज्ञातव्यम्। अनेन नाम केन प्रकारेण? यथा अहम् अत्र बोधयन् अस्मि। अहं नाम अहम् अमरसिंहः, कोशकारः।
तर्हि स्त्री नाम शब्दानां कश्चन लिङ्गधर्मविशेषः। पुमान् नाम पुल्लिङ्गे विद्यमानाः शब्दाः, नपुंसकं नाम नपुंसकलिङ्गे विद्यमानाः शब्दाः। ते एवमेवं प्रकारेण ज्ञेतव्यं। कथं ज्ञातव्याः एते शब्दाः, कथं ज्ञातव्याः, अथवा इदं स्त्रीपुंनपुंसकम् इदं कथं ज्ञेयम् इति चेत् प्रायशः रूपभेदेन। प्रथमं तत्र उपायं कथयति, रूपभेदेन इति। प्रायशः इत्यस्य अर्थः भवति बाहुल्येन। तत्र प्राय इति शब्दात् तत्र बह्वल्पार्थात् छकारकादन्यतरस्याम् इति पाणिनेः किञ्चन सूत्रं वर्तते। तेन सूत्रेण शस् इति प्रत्ययः भवति। तस्य शस् इति सकारस्य ऋतुविसर्गादिकं भवति। अत्र तु सन्धिवशात् ओकारः श्रूयते। प्रायशः इत्यस्य अर्थः भवति बाहुल्येन नाम अधिकतया, कार्त्स्येन इति न, अथवा कृत्सनतया इति न, अथवा समग्रतया इति न, प्रायशः अधिकतया नाम 99% मम अस्मिन् ग्रन्थे रूपभेदेन स्त्रीपुंनपुंसकं ज्ञेयम् इति अन्वयः। इदानीम् अत्र इदं ज्ञातव्यं, किम् अत्र रूपमुच्यते, कश्च अत्र रूपस्य भेदः विवक्षितः इति चेत् तत्र भवन्तः अमरटीकां पश्यन्ति, सुधाटीकां यदि, तत्र सः कथयति, अहं टीकां न दर्शयन् अस्मि अधुना यतः सः विषयः सरलः, अपि च सुधाटीकायाः अपि सर्वोऽपि विषयः मया अत्र न वक्ष्यते। किमर्थमिति चेत् तत्र अत्यन्तं प्रौढाः अपि केचन विषयाः सन्ति। भवतां जिज्ञासा यदि भविष्यति तदा द्रक्ष्यामः। अन्यथा सामान्यतया श्लोकस्य अर्थः ज्ञातः, नाम अग्रे कोशम् अवगन्तुं श्लोकस्य यावान् अर्थः अपेक्षितः तावान् अर्थः पर्याप्तः। यतः सुधाटीका वस्तुतः बालोपकारिणी अपि अस्ति, विद्वदुपकारिणी अपि अस्ति। तत् कुतः इति चेत् भानुजीदीक्षितमहोदयेन तत्र अन्येषाम् अमरकोशस्य टीकाकाराणां खण्डनमपि कृतम् अस्ति। अतः खण्डनविषयः किञ्चित् तत्र प्रौढतां भजते। सद्यः अस्माभिः खण्डनविषये न च पतनीयम् अस्ति, यतः वयम् अत्र आरम्भस्तरे अध्ययनाय आगताः स्मः इति अहं चिन्तयामि। तर्हि स तत्र कथयति, रूपभेदेन ज्ञातविसर्गबिन्दुरूपेण स्त्रीनपुंसकं बोध्यम्। अर्थात् पश्यन्तु, कुत्रचित् केषाञ्चन शब्दानाम् अन्ते ई श्रूयते, केषाञ्चन शब्दानाम् अन्ते आ श्रूयते, केषाञ्चन शब्दानाम् अन्ते अह इति श्रूयते, केषाञ्चन शब्दानाम् अन्ते अम् इति श्रूयते। यथा ई इति यादृशस्य शब्दस्य अन्ते श्रूयेत तादृशः शब्दः नदी एतादृशः द्रक्ष्यते क्वचित् अग्रे अस्माभिः कोशेषु। क्वचित् कस्यचन शब्दस्य अन्ते आकारः श्रोष्यते, यथा लता। कस्यचन शब्दस्य अन्ते तत्र अह श्रोष्यते, यथा ग्रामः। कस्यचन शब्दस्य अन्ते पत्रम् इति श्रोष्यते। अतः एतादृशरूपभेदः तत्रापि शब्दस्य अन्ते यः स्वरः अस्ति अथवा अन्तिमभागः अस्ति, तस्मिन् तस्य शब्दस्य अन्तिमभागे रूपभेदेन लिङ्गं ज्ञातव्यं। पश्यतु कियत् सरलतया आरम्भं कुर्वन् अस्ति, नाम अध्येतुः कृते कियत् सारल्येन बोधयन् अस्ति अमरकोशकारः। यथा वयं आद्ये स्तरे सम्भाषणशिबिरं कोऽपि आगच्छति खलु, तस्य कृते बोधयामः। यत्र ई इति आगच्छति तत् स्त्रीलिङ्ग, ईकार स्त्रीलिङ्गम् अस्ति। यस्य अन्ते आ इति आगच्छति तत् आकारान्त स्त्रीलिङ्गम् अस्ति। यस्य अन्ते अह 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 इति श्रूयते पुल्लिङ्गे, यस्य अन्ते अं पत्रं फलं द्वारम् इत्यादिकम् अमं श्रूयते तत् नपुंसकलिङ्गे अस्ति इति यथा सरलतया बोधयामः खलु, तथा एषापि वदति रूपभेदेन। नाम रूपभेदेन भवन्तः तत्र ऊहां कुर्वन्तु, तर्कं कुर्वन्तु यत् एषः यस्य अन्ते ई अस्ति, यस्य अन्ते आ अस्ति, अह अम्। यद्यपि ई यस्य अन्ते अस्ति सः स्त्रीलिङ्गे अस्ति, आ यस्य अन्ते अस्ति सः आकारान्त स्त्रीलिङ्गः अस्ति, एवमेव अह यस्य अन्ते अस्ति सः पुल्लिङ्गे अस्ति, अम् यस्य अन्ते अस्ति सः नपुंसकलिङ्गे अस्ति इति एतं विषयमपि सः सूक्ष्मतया अग्रे बोधयिष्यति।
इ आ इति यस्य अन्ते भवति स्त्रियां तत् स्त्रियां भवति स्त्रीलिङ्गे भवति एवं रीत्या भवन्तः आरम्भे एव द्रक्ष्यन्ति अग्रे अग्रे नाम सः विना सूत्राणि नाम पाणिनेः अष्टाध्याय्याः अथवा लिङ्गानुशासनाख्यं ग्रन्थं विना नाम विना सूत्राणि मन्दं मन्दम् अग्रे अभ्यासं कारयिष्यति यत् पश्यन्तु एवं रूपभेदं किञ्चित् रूपव्यत्यासः रूपवैचित्र्यं गृहीत्वा भवन्तः झटित्येव लिङ्गस्य ज्ञानं कर्तुं शक्नुवन्ति इति भावः समीचीनम् अतः प्रायशः रूपभेदेन स्त्रीनपुंसकं स्त्रीपुंनपुंसकं ज्ञेयं मम अस्मिन् ग्रन्थे इति एकम् उपायं कथितवान् सः लिङ्गस्य ज्ञानाय अपरं किं कथयति यत् तत्र साहचर्याच्च कुत्रचित् इति साहचर्यात् अपि तत्र स्त्रीपुंनपुंसकलिङ्गं ज्ञातव्यं ज्ञेयं मम अस्मिन् ग्रन्थे यथा क्वचित् किमस्ति एतत् सर्वं कस्यचित् शब्दस्य अन्ते नापि भवति इ आ अह यथा एकः शब्दः वर्तते अश्वयुक् इति वदामः इदानीं पश्यामः अत्र रूपभेदेन कस्य रूपेण सः अत्र तुलनां कुर्यात् इ आ अह किम् अस्य शब्दस्य लिङ्गं स्यात् तर्हि तादृशसन्दर्भे तादृशसमये भवन्तः तत्र साहचर्यं नाम निश्चितलिङ्गेन आनन्तर्यं साहचर्यम् इति कथयति तत्र भानुजीदीक्षितमहोदयः नाम यस्य शब्दस्य कश्चन किमपि निश्चितं लिङ्गं मया उक्तं वर्तते कस्यचित् शब्दस्य रूपभेदेन अथवा रूपविशेषं पुरस्कृत्य मया क्वचित् लिङ्गम् उक्तं वर्तते तादृशेन शब्देन सह कस्यचन अन्यस्य शब्दस्य यदि साहचर्यम् अस्ति नाम सन्निधिः अस्ति तर्हि तस्य शब्दस्य सहकृतस्य शब्दस्य तदेव लिङ्गं भवद्भिः अवगन्तव्यं यत् मया निश्चितलिङ्गेन तत्र सविधे एव नाम तेन सह एव साहचर्येण नाम तेन सह एव तत्रैव मया लिखितं भवति अथवा निर्दिष्टं भवति यथा उदाहरणाय तत्र अमरकोशे प्रथम काण्डस्य तृतीयवर्गस्य 21तमे श्लोके अश्वयुगश्विनी अश्विनी इति लिखति सः तर्हि एतत् मया यद्यपि विभज्य लिखितं सः तु अत्र एवं लिखति अमरकोशे तु एवं पङ्क्तिः लप्स्यते अश्वयुगश्विनी अश्वयुगश्विनी इति एतद् यदा अस्माभिः विच्छिद्य वक्ष्यते तदा अश्वयुग् अश्विनी इति वक्ष्यते समीचीनम् इति विच्छिद्य वक्ष्यते तर्हि पश्यन्तु अत्र नित्यलिङ्गं नाम सर्वत्र इ इति यस्य अन्ते श्रूयते प्रायशः इत्युक्तं तदपि क्वचित् अपवादाः अपि सन्ति इत्यपि स्मरन्तु यतः केचन ईकारान्त पुल्लिङ्गशब्दाः अपि सन्ति तत्र तु विशेषतया सः निर्देशं करिष्यति यत् अत्र नैव भो एषः ईकारान्तः अस्ति चेदपि एषः पुल्लिङ्गे एव अस्ति यथा वातप्रमी इत्यादयः शब्दाः पुल्लिङ्गे अग्रे पठिष्यन्ते अस्माभिः अथवा बहुलिङ्गिनः अपि शब्दाः केचन ईकारान्तः द्रक्ष्यन्ते अतः तथापि प्रायशः नाम आधिक्येन यः विषयः मया प्रसिद्धः उक्तः वर्तते अर्थात् ईकारान्तः नाम स्त्रीलिङ्गे तर्हि अत्र अश्विनी इति ईकारान्तः दृश्यते खलु एतद् ईकारान्तं पदं दृष्ट्वा अथवा अस्य साहचर्येण एतेन सह एव अन्यः अपि शब्दः पठितः अस्ति यः अश्वयुक् सः अपि शब्दः अस्माभिः स्त्रीलिङ्गे एव बोद्धव्यः इति भावः अथवा अश्वयुक् इत्यनेन शब्देन सह साहचर्यम् अस्ति सः चरति इति सहचरः सहचरस्य भावः साहचर्यम् इति भवति अतः सः नाम साहचर्यबलात् अपि अस्माभिः अत्र शब्दानां लिङ्गं ज्ञातव्यम् एवमेव अग्रे अग्रे यत्र विशेषणं वयं द्रक्ष्यामः अरे अश्वयुक् एतादृशाः अन्येपि बहवः शब्दाः अग्रे सन्ति ते तु हलन्ताः दृश्यन्ते परन्तु अपि च तस्य प्रसिद्धं रूपमपि न किमपि दृश्यते यत् प्रसिद्धं रूपम् अत्र उक्तं येन लिङ्गज्ञानं भवितुम् अर्हति इति तादृशमपि नास्ति तर्हि तस्य शब्दस्य किं लिङ्गं कस्मिन् लिङ्गे सः शब्दः अस्माभिः ज्ञातव्यः इति चेत् झटिति तत्र अवगन्तव्यं तस्य पुरतः वा पृष्ठतः वा द्रष्टव्यं पुरतः पृष्ठतः विद्यमानः शब्दः कस्मिन् लिङ्गे अस्ति तद् दृष्ट्वा एव ज्ञायते
ओह एषः पुल्लिङ्गे अथवा एषः नपुंसकलिङ्गे अथवा एषः स्त्रीलिङ्गे झटिति तस्य लिङ्गम् एव अस्माभिः सह चरितस्य शब्दस्य अपि लिङ्गं ज्ञातव्यम् इति द्वितीयः विषयः अस्ति मान्याः। समीचीनं। कुत्रचित् नाम क्वचित् क्वचित् संवेर्। अग्रे कथयति तद्विशेषविधेः क्वचित् अन्यम् उपायं कथयति नाम तद्विशेषविधेः क्वचित् स्त्रीपुंनपुंसकम् इति ज्ञातव्यम् इति भावः। समीचीनम्। इदानीं तत्र अत्र पश्यन्तु तस्य विशेषः तद्विशेषः तस्य कस्य लिङ्गस्य कस्य कस्य त्रिविधस्य लिङ्गस्य विशेषः तद्विशेषः तद् विशेष अत्र एवं विग्रहः कर्तव्यः आदौ एवं विग्रहः कर्तव्यः विशेषश्चासौ विधिश्च विशेषविधिः आदौ कर्मधारे परतया विग्रहं कुर्मः विशेषश्चासौ विधिश्च विशेषविधिः तस्य विशेषविधिः तद्विशेषविधिः। तर्हि कस्य विशेषविधिः इति चेत् शब्दस्य यल्लिङ्गं वर्तते तस्य लिङ्गस्य विशेषेण यः विधिः अथवा यद् विधानं तद्विशेषविधेः द्वारा अपि क्वचित् कुत्रचित् अस्माभिः लिङ्गविधानम् अस्मिन् अमरकोशग्रन्थे ज्ञातव्यम् इति भावः। इदानीं यथा तत्र अमरकोशस्य प्रथमकाण्डस्य सप्तमस्य वर्गस्य षष्ठे श्लोके एकं वाक्यं लिखति एषः विशेषविधिः कथमस्ति इति अपि परिचाययामि। तत्र लिखति भेरी स्त्री दुन्दुभिः पुमान् दुन्दुभिः पुमान् इति तत्र पङ्क्तिः अग्रे अस्माभिः पठिष्यते प्रथमकाण्डस्य सप्तमे वर्गे। अत्र शब्दस्य विशेषेण लिङ्गम् उक्तं वर्तते भेरी स्त्री भेरी इति शब्दः वाद्यविशेषः भवति खलु हस्ताभ्यां ताड्यते शब्दं करोति डन् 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 इत्यादिकं सा भेरी इत्युच्यते। भेरी स्त्रीलिङ्गे भवति इत्यनयोः अर्थः समानः। तत्र यदि विशेषण निर्देशः न क्रियते साहचर्यवशात् कदाचित् दुन्दुभिशब्दः अपि स्त्रीलिङ्गे एव भवेत् मया विशेषेण विधिः अपि करिष्यते लिङ्गेन यत्र पठितॄणां तत्र भ्रमः न स्यात्। अतः भेरी शब्दः स्त्रीलिङ्गे दुन्दुभिशब्दस्तु पुल्लिङ्गे भवति इति विशेषतया तस्य शब्दस्य लिङ्गनिर्देशः अपि मया अग्रे करिष्यते इति अस्य लिङ्गज्ञानोपायक्रमे अस्य प्रथमस्य श्लोकस्य अर्थः भवति मान्याः। समीचीनम्। अद्य तावत् चतुर्थस्य श्लोकस्य इतोपि लिङ्गज्ञानोपाये श्लोकद्वयम् अवशिष्यते। अद्य तावत् वयम् अग्रिमश्लोकस्य पारायणं कुर्मः। अस्य अर्थं तु अहम् अग्रिमकक्षायां कथयिष्यामि मान्याः। अतः एकवारं पारायणं कुर्मः। भेदाख्यानाय न द्वन्द्वो भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानाम् अनुक्तानां क्रमादृते इति। समीचीनम्। अस्तु अग्रिमस्यापि श्लोकस्य पारायणं कुर्मः। त्रिलिङ्ग्यान् त्रिष्विति पदम् मिथुने तु द्वयोरिति
निषिद्धलिङ्गं शेषार्थं निषिद्धलिङ्गं शेषार्थं त्वन्तार्थादिनपूर्वभाक् त्वन्तार्थादिनपूर्वभाक् इति। समीचीनं। तर्हि अस्तु मान्याः, अद्य एषा कक्षा अर्धघण्टात्मिका एव क्रियते। पर्वसु भवन्तः अपि तत्र मग्नाः स्युः, ममपि कानिचन कार्याणि सन्ति, अतः अद्य एषा कक्षा अर्धघण्टात्मिका एव कृता। अग्रिमा कक्षा निश्चयेन 45 निमेषात्मिका भविष्यति। इदानीं तर्हि तत्र क्षणमेकम्, भवतां यदि कोऽपि तत्र प्रश्नः अस्ति तर्हि भवद्भिः उपस्थापयितुं शक्यते, अन्यथा अद्यतनसत्रं वयं मङ्गलमुखेन अत्रैव समाप्तिं नेष्यामः। मम शब्दः श्रुतः खलु भवद्भिः? गतपर्यायवत् धन्यवादः। गतपर्यायवत् न जातं खलु अद्यथा। तर्हि भवतु, तर्हि मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धो रगहादस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रियेतामृताय च। नमः सर्वेभ्यः भवद्भ्यः। अग्रिमकक्षायाम् अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। सर्वेभ्यः धन्यवादः। नमो नमः आचार्यः। नमः।